मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अनन्तरम् अवैः इति वृद्धिः असाधुरेव इत्यभवत् इति मन्ये। अनन्तरं विद्यते वार्तिक अक्षादूहिन्याम् उपसंख्यानम् अक्षादूहिन्याम् उपसंख्यानम् इति। अक्षशब्दात् परे ऊहिनी शब्दः यदि भवति तर्हि तत्रापि वृद्धिः वक्तव्या इत्यभिप्रायः। तत्रापि वृद्धिः वक्तव्या इति। तथा च तत्र ऊहु इति ऊहिनी इति ऊहवितर्के इति धातोः ऊहनम् ऊहः सो अस्य अस्ति इति ऊहिनी इति भवति। ऊहः अस्य अस्ति इति ऊहिनी इति। तथा च अक्षशब्दात् ऊहिनी शब्दे परे पूर्वपरयोः अज्वर्णयोः वृद्धिः एकादेशः स्यात् इत्यर्थः। तथा च अक्ष ऊहिनी इत्यवस्थायाम् अक्षौहिणी इति रूपं भवति। तत्र अक्षौहिणी इति रूपं सिद्ध्यति इत्यभिप्रायः। अक्षाणाम् ऊहिनी इति तत्र विग्रहः। अर्थात् अक्षौहिणी इत्यस्य परिमाणविशेषविशिष्टा सेना इत्यर्थः। परिमाणविशेषविशिष्टा सेना तत्र अक्षौहिणी इत्यस्य सेनायां तत्र संख्या कथं गणनीयम् इत्यस्य तत्र अधः लिखति। अक्षौहिण्यः सप्ततिः अष्टशतान्येकविंशतिसहस्रं द्विरदास्तथा रतास्तत् त्रिपञ्चगुणकास्तुरङ्गनराः इति तत्र संख्या दत्तं वर्तते। पठन्तु अवगम्यते तावदेव। एवम् अनन्तरं विद्यते स्वादिरेरिणोः इति। स्वादिरेरिणोः तत्र स्वादिरेरिणोः इत्यस्य स्वशब्दात् ईरशब्दे अथवा ईरन् शब्दे परे ईरिन् इति ईरशब्दे परे ईरिन् शब्दे परे च पूर्वपरयोः अचोः अज्वर्णयोः वृद्धिः एकादेशः स्यात् इति अस्य वार्तिकस्य अभिप्रायः। तत्र स्वैरः इति रूपं सिद्ध्यति। स्वैरः इत्युक्ते ईर् गतौ इति धातुः भावे घञ् प्रत्ययः भवति। तत्र स्वेन छन्देन ईर इति विग्रहः। तथा च तत्र स्वैरः इति रूपं सिद्ध्यति। स्व ईर इति स्थिते गुणे यद्यपि गुणः प्राप्तः गुणे प्राप्ते अनेन वार्तिकेन वृद्धिः अर्थात् अपवादत्वेन वृद्धिः आगच्छति। स्वेन ईरितुं योग्यः स्वेन ईरितुं शीलम् अस्य इति स्वैरी इति वक्ति। स्वैरी इत्यस्य स्व ईरिन् इत्यवस्थायां गुणे प्राप्ते अपवादत्वेन अयं वार्तिकः आगच्छति। तथा च स्वैरी इति रूपं सिद्ध्यति। स्वैरिणी इति स्वैरिणी इति रूपं सिद्ध्यति। अनन्तरं प्रादुहोडोड्येशैष्येषु एतत् सर्वमपि यद्यपि एते वार्तिकाः लघुकौमुद्यामपि आगताः सत्यं खलु, परन्तु अत्र कश्चन विशेषः वर्तते तद्वदामि। प्रादुहोडोड्येशैष्येषु इति तत्र प्रा इत्युपसर्गात् ऊह ऊढ ऊढि एष एष्य एतेषु पदेषु परेषु पूर्वपरयोः वर्णयोः अज्वर्णयोः वृद्धिः एकादेशः स्यात् इति सूत्रार्थः संपद्यते।
तथा च प्रौहः इत्यस्ति इदानीं प्रऊहः इति ऊहवितर्के इति धातोः घञ् प्रत्ययः भवति तथा च प्रऊहः इति स्थिते अत्र यद्यपि गुणः प्राप्तः आद्गुणः इति अपवादत्वेन इदम् अयं वार्तिकः आगच्छति वृद्धिः भवति तथा च प्रौहः इति रूपं सिद्ध्यति इति। एवमेव प्रौढः इति प्रौढः इत्यत्रापि प्रऊढ इत्यवस्था ऊढः इति अवस्थायां यद्यपि तत्र वः प्रापणे इति धातुः तप्रत्ययः भवति तस्य तदा वः इत्यत्र वकारस्य वचिस्वपि यजादीनाम् इति सम्प्रसारणम् इत्यादि आगत्य वहु इत्यत्र हकारस्य होडः इति ढत्वम् आगत्य सर्वं तत्र जशस्ततोस्त इति इत्यादि सूत्रेण धत्वम् इत्यादि ष्टुत्वं ढोडे लोपः इति ड्रलोपे पूर्वस्य दीर्घोणः इति दीर्घः आगत्य ऊढः इति रूपं सिद्ध्यति। तन्मास्तु केवलम् उक्तवान् अहं परन्तु भवद्भिः ऊढः इत्यवस्थायाम् इति वदतु। तत्र यद्यपि गुणे प्राप्ते अपवादेन अयं वार्तिकः आगच्छति वृद्धिः तथा च प्रौढः इति रूपं सिद्ध्यति इत्यभिप्रायः। एवमेव प्रौढः एवं प्रौढिः इति प्रऊढिः प्रएषः प्रैष्यः प्रैषः प्रएष्यः प्रैष्यः इति इत्यादि रूपाणि भवन्ति इति। अत्र कश्चन विशेषः वर्तते। भोः इदानीं प्रऊढः इत्यवस्थायाम् ऊढशब्दे परे अत्र वृद्धिः विहिता तथा च वृद्धिः आगच्छति। एवं सति प्रऊढवान् इत्यस्ति इति मन्यताम्। प्रऊढवान् इति प्रऊढवान् इत्यत्रापि तत्र ऊढवान् इति शब्दे ऊढ इति शब्दस्यापि तत्र सत्वम् अर्थात् सः शब्दः अपि वर्तते ऊढ इति शब्दः अपि वर्तते। तथा च ऊढवान् इत्यस्मिन् शब्दे ऊढ इति शब्दः वर्तते इति कृत्वा प्रादुहोडोड्डेशैशेषु इति वार्तिकेन ऊढशब्दस्य परे विद्यमानत्वात् तत्रापि वृद्धिः स्यात् इति चेत् तत्र वक्ति भोः तत्र वृद्धिः न भवति इति। कुतः इत्युक्ते काचन परिभाषा विद्यते। परिभाषा अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति। अर्थवद्ग्रहणे न अनर्थकस्य ग्रहणम् इति। अयम् अभिप्रायः भोः प्राऊढः इत्यत्र विद्यमान ऊढशब्दस्य अर्थः विद्यते अतः सः शब्दः अर्थवत् शब्दः तथा च अर्थवत् ग्रहणे न अनर्थकस्य परन्तु ऊढवान् इत्यत्र विद्यमान ऊढवान् शब्दैकदेशे विद्यमान शब्दैकदेशः ऊढ इत्यस्य अर्थः नास्ति केवलम् ऊढः इति शब्दस्य अर्थः विद्यते परन्तु ऊढवान् इत्यत्र विद्यमान मध्ये विद्यमान ऊढशब्दस्य अर्थः नास्ति। यथा इदानीं मानसः इत्यस्य अर्थः विद्यते केवलं तत्र विद्यमान मान् इत्यस्य अर्थः नास्ति। मानसः इत्यस्य अर्थवद्ग्रहणे मानसः इत्यस्य ग्रहणे केवलं मान् इत्यस्य ग्रहणं न भवति। इदानीम् अधोक्षज इत्यस्ति कश्चन शब्दः तत्र अधोक्षजशब्दस्य अर्थः विद्यते तत्र एकदेशे विद्यमान अधो इत्यस्य अर्थः नास्ति। सुब्रह्मण्य इति शब्दस्य अर्थः विद्यते सुब्रह्मण्यः इति तत्र मध्ये एकदेशे विद्यमान सुब्र इत्यस्य अर्थः नास्ति। अतः अर्थवद्ग्रहणे न अनर्थकस्य ग्रहणं तथा च ऊढ इति शब्दस्य अर्थः विद्यते इति कृत्वा तस्य ग्रहणं क्रियते न तु ऊढवान् इत्यत्र विद्यमान एकदेशे विद्यमान ऊढ इति शब्दस्य। तथा च प्राऊढवान् इत्यवस्थायां तत्रापि वृद्धिः स्यादिति वक्तुं न शक्यते तस्य ग्रहणमेव न क्रियते। अत्र भोः इयं परिभाषा वर्तते इत्यत्र किं मानं प्रमाणं किम् इयं परिभाषा वर्तते इत्यत्र प्रमाणं किम् इति चेत् तत्र महर्षि पाणिनिः ज्ञापितवान् अस्ति। ज्ञापकं विद्यते किञ्चित्
कुत्र इत्युक्ते किञ्चित् सूत्रं वर्तते व्रश्च ब्रस्ज सृज मृज यज राज ब्राज छशांशः इति सूत्रं विद्यते। श्रुतवन्तः वा सूत्रं? श्रुतवन्तः खलु? भवतु। तर्हि व्रश्च ब्रस्ज सृज मृज यज राज ब्राज छशांशः इति तत्र यद्यपि षत्वं विधीयते तत्र, परन्तु अत्र अयम् आक्षेपः, भोः इदानीं व्रश्च ब्रस्ज सृज मृज यज राज ब्राज इत्यस्ति। राज इत्यनन्तरं ब्राज इति शब्दस्य ग्रहणं व्यर्थं। राज तत्र राजृदीप्तौ ब्राजृदीप्तौ इति धातु वर्तेते, अर्थात् धातुद्वयं वर्तते तत्र। तथा च राजृदीप्तौ इत्यस्य ग्रहणे ब्राजृ इत्यस्य ग्रहणं व्यर्थमेव। कुतः इत्युक्ते राज इत्यत्र यः रेकोपरेखाविन्यास अर्थात् यादृश आनुपूर्वी विशिष्टः शब्दः वर्तते स एव आनुपूर्वी विशिष्टः ब्राज इत्यत्रापि वर्तते। भकारः अधिकः वर्तते तावदेव। तथा च राजग्रहणेन राजृदीप्तौ यदि षत्वं भवति चेत् तर्हि ब्राज इत्यत्रापि षत्वं भवत्येव। कुतः राज इति आनुपूर्वी विशिष्टस्य ब्राजृ इत्यत्रापि सत्वात्। तथा च ब्राजृ इत्यस्य ग्रहणं व्यर्थमेव स्यात्। परन्तु ग्रहणं कृतवान् महर्षिपाणिनिः। तेन किं ज्ञायते अस्माभिः इत्युक्ते अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति। कुतः केवलं ब्राजृ इत्यस्य अर्थः विद्यते, परन्तु तत्र विद्यमान एकदेशे विद्यमान ब्राजृ इत्यत्र विद्यमान राजृ इत्यस्य अर्थः नास्ति। अतः प्रत्येकं यदि राज इत्यनेनैव ब्राज इत्यत्र विद्यमानस्यापि षत्वं स्यात् चेत् तर्हि ब्राज इत्यस्य ग्रहणं न कुर्यात् महर्षिः, परन्तु कृतवान् वर्तते, कृतवान् सः। अतः अनेन किं ज्ञायते अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति। अर्थवतः ग्रहणे अनर्थकस्य ग्रहणं न कर्तव्यम् इति। तथा च अत्र प्रकृते ऊढ इति अर्थवतः ग्रहणे अनर्थकस्य ऊढवान् इत्यत्र एकदेशे विद्यमान ऊढ इत्यस्य ग्रहणं न कर्तव्यं। तथा च तस्य वृद्धिः न भवति, अपि तु किं भवति इत्युक्ते तत्र ऊढवान् इत्यत्र प्राऊढवान् इत्यवस्थायाम् आद्गुणः इति गुणः आगच्छति, प्रौढवान् इति रूपं सिद्ध्यति, न तु तत्र वृद्धिः भवति। तथा च ऊढ इत्यनेन तान्तमेव गृह्यते, न तु तवत्तन्तम्। अर्थात् तान्तं नाम तप्रत्ययान्तशब्दः ऊढ इति शब्दः, त्ववतु प्रत्ययान्तशब्दः ऊढवान् इति शब्दः, सः न गृह्यते इत्यभिप्रायः इति अवगम्यते। तत्र यद्यपि एतावदलं भवतां चिन्तनं कृते, अथापि कश्चन विशेषः किञ्चित् वदामि तावदेव। यदि अवगन्तुं शक्यते चेत् स्वीकुर्वन्तु, चिन्तनमपि वदन्तु। यदि अवगन्तुं न शक्यते चेत् त्यक्तुमपि शक्यते। यद्यपि अन्यत्र आयाति, अन्यत्र ग्रन्थे आयाति अयं विषयः। यत्र कुत्रापि ज्ञापकम् इति वदति खलु, ज्ञापकं महर्षिपाणिनिना ज्ञापितम् इति। ज्ञापकम् इति यत्र व्यवहारः क्रियते, ज्ञापकम् इति ब्राज तत्र वक्ति अर्थवद्ग्रहणे न अनर्थकस्य ग्रहणं व्रश्च इति सूत्रे राजेः पृथक् ब्राजिग्रहणज्ञापकात् इति। यत्र ज्ञापकम् इति वक्ति तत्र अंशचतुष्टयेन भाव्यम्, अंशचतुष्टयेन भाव्यम्। अंशचतुष्टयं यत्र भवति तत्र ज्ञापकम् इति वक्तुं शक्यते। अंशचतुष्टयं किं तद् अंशचतुष्टयम् इत्युक्ते पुरतो वैयर्थ्यं, पुरतो वैयर्थ्यं, पश्चात् किञ्चिदर्थकल्पनं, पश्चात् किञ्चिदर्थकल्पनं, स्वांशे चारितार्थ्यम्, अन्यत्र फलम् इति।
पुरतो वैयर्थ्यं पुरतो वैयर्थ्यं पश्चात् किञ्चिदर्थकल्पनं स्वांशे चारितार्थ्यम् अन्यत्र फलम् इति। इदानीं पश्यतु, अंशचतुष्टयमपि अत्र वक्तुं शक्यते। इदानीं पुरतो वैयर्थ्यम्, इदानीं किम् अभवत्, यदि राज इति ग्रहणेन ब्राज्र इत्यत्रापि षत्वं भवति इति वक्तुं यदि शक्नुमः, तर्हि राज इत्यस्मात् पुरतः विद्यमान ब्राज इत्यस्य ग्रहणं व्यर्थं भवति। अतः पुरतो वैयर्थ्यम् आगतम्। अनन्तरं किं क्रियते, वैयर्थ्यं तत्र व्यर्थम् इति न वक्तव्यम्। अतः पश्चात् किञ्चित् अर्थकल्पनं क्रियते। किम् अर्थकल्पनं क्रियते, अर्थवद्ग्रहणेनानर्थकस्य ग्रहणम् इति। तथा च पश्चात् किञ्चित् अर्थकल्पनमपि विद्यते। एवं सति स्वांशे चारितार्थ्यं नाम तत्र ब्राज इत्यस्य चारितार्थ्यं, किं चारितार्थ्यं, तस्यापि षत्वं भवति इति उक्तत्वात्, अर्थात् ब्राज इत्यस्य षत्वं भवति इति स्वांशे चारितार्थ्यं वर्तते। अर्थात् अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति नियमेन किं भवति, अर्थवतः ग्रहणे ब्राज्र इत्यस्यैव भवति, न तु ब्राज्र इत्यत्र विद्यमान एकदेशस्य भवति इति तत्र स्वांशे चारितार्थ्यं नाम प्रयोजनवत्वं, प्रयोजनार्थ्यमपि वर्तते इति। एवं अन्यत्र फलम् इत्युक्ते अर्थवद्ग्रहणेन अनर्थकस्य ग्रहणम् इति परिभाषाकल्पनेन अन्यत्र कुत्र फलं, प्रोढवान् इत्यत्र फलं। प्रोढवान् इत्यत्र न भवति तत्र अनेन नियमेन। अतः प्राऊढवान् इत्यवस्थायां किं भवति, तत्र गुणः आगच्छति, न तु वृद्धिः इति तत्र फलमपि वर्तते। अन्यत्र फलं एतादृशन्यायस्य। तथा च ज्ञापकम् इत्युक्ते एतत् चतुष्टयेन भाव्यम् इति ग्रन्थे कथयन्ति। तत्र परिभाषेन्दुशेखर इति ग्रन्थः वर्तते, तत्र आगच्छति एतत् सर्वं। तथापि स्वीकुर्वन्तु, यदि शक्यते चेत् चिन्तनं वदन्तु, नो चेत् त्यक्तुमपि शक्यते। भवतु। अनन्तरं विद्यते, तत्र वाक्यं पठामि। प्रादुहोडो डेशैशेषु प्रौहः प्रौढः अर्थवद्ग्रहणे नानर्थकस्य ग्रहणं व्रश्च इति सूत्रे राजेः पृथक् ब्राजिग्रहणज्ञापकात् ग्रहणात् ज्ञापकात् तेन ऊढग्रहणेन तान्तमेव गृह्यते, न तु तवत्वन्तस्य एकदेशः प्रौढवान् प्रौढिः प्राऊढिः इत्यवस्थायामपि तत्र यद्यपि गुणः प्राप्तः, अनेन वार्तिकेन तत्र वृद्धिः आगच्छति। इष इच्छायां तुदादिः ईशगतौ दिवादिः इति। ईश आभीक्ष्णे क्रियादिः तेषां घञि ण्यति च येषः येष्यः इति रूपम्। अत्र येषः एवं प्रादुहूढो डेशैष्येषु इति येष येष्य इत्युक्तवन्तः खलु। तत्र येषः इति कः धातुः गृह्यते, कः धातुः, कस्य धातोः इदं रूपम् इति चेत् तत्र वक्ति इष इच्छायां तुदादिगणे आयातः, इषगतौ दिवादिगणे आयातः, इष आभीक्ष्णे क्रियादिः तेषां घञि येषः रूपं भवति। घञि प्रत्यये सति येषः इति रूपं, ण्यत् प्रत्यये सति येष्यः इति रूपं सिद्ध्यति। तत्र पररूपं यद्यपि प्राप्तः, येङि पररूपम् इति सूत्रेण, येङादौ धातौ परे पररूपम् इति, परन्तु पररूपं बाधित्वा अनेन वार्तिकेन वृद्धिः आगच्छति। तथा च प्रैषः प्रैष्यः इति। यस्तु ईश उञ्चे यश्च ईश गतिहिंसा दर्शने तु तयोः दीर्घोपदत्वात् ईशः ईष्यः इति भवति। तत्र
यद्यपि ईशगतौ इत्यादि धातूनां तावत् ण्यत् प्रत्यये वा अथवा घञ् प्रत्यये वा किं भवति तत्र पुगन्तलघुपदस्य च इति सूत्रेण तत्र गुणः आगच्छति, लघुपदगुणः। परन्तु ईशगतिहिंसादर्शनेषु ईश उञ्चे इत्यादि धातूनां गुणः न भवति। कुतः? ईश इति ईकारः दीर्घः वर्तते, परन्तु तत्र लघुपदगुणः उक्तवन्तः। लघु नाम ह्रस्वः, तथा च ह्रस्वं लघु इति सूत्रं पठितवन्तः खलु संज्ञाप्रकरणे। तथा च ह्रस्वस्य एव गुणः भवति। तथा च तत्र यदि घञ् प्रत्ययः भवति चेत् एषः इति रूपं न भवति, अपि तु ईशः इति रूपं भवति। एवं ण्यत् प्रत्यये सति एष्यः इति न भवति, ईष्यः इति रूपं भवति। अतः तत्र आद्गुणः इति गुणः एव आगच्छति, न तु अनेन वार्तिकेन वृद्धिः। तथा च प्रेषः प्रेष्यः इति रूपं सिद्ध्यति इत्यभिप्रायः। अवगतं वा? एवं किञ्चिदपि अत्रापि किञ्चित् वक्तव्यं वर्तते, परन्तु श्वः कुर्मः। अद्यालं भवतु। व्यासाय भवनाशाय हरये नमः।